गत्वा सान्दीपनिमत चतुष्षष्टिमात्रैरहोभिः सर्वज्ञस्त्वं सह मुसलिना सर्वविद्यां गृहीत्वा पुत्रं नष्टं यमनिलयनाद् आहृतं दक्षिणार्थं दत्त्वा तस्मै निजपुरमगाः नादयन् पाञ्चजन्यं स्मृत्वा स्मृत्वा पशुपशुदृशः प्रेमभारप्रणुन्नाः कारुण्येन त्वमपि विवशः प्राहिणोरुद्धवं तं किञ्चामुष्मै परमसुहृदे भक्तवर्याय तासां भक्त्युक्त्रेकं सकलभुवने दुर्लभं दर्शयिष्यन् त्वन्माहात्म्य प्रतिमपि शुनं गोकुलं प्राप्य सायं त्वद्वार्ताभिः बहुसरमयामास नन्दं यशोदा प्रातर्दृष्ट्वा मणिमयरथं शङ्किता पङ्कजाक्षः श्रुत्वा प्राप्तं भवतनुचरं त्यक्तकार्याः समीयुः दृष्ट्वा चैनं त्वदुपमलसत् वेषभूषाभिरामं स्मृत्वा स्मृत्वा तव विलसितान् उच्चकैस्तानि तानि वृद्धालापाः कथमपि पुनर्गद्गदां वाचमूचुः सौजन्यादीन् निजपरभिदाम् अप्यलं विस्मरन्त्यः। श्रीमन् किं त्वं पितृजनकृते प्रेक्षितो निर्दयेन क्वासौ कान्तो नगरसुदृशां हा हरे नातपायाः आश्लेषाणाम् अमृतवपुषो हन्त ते चुम्बनानाम् उन्मादानां गुहकवचसां विस्मरेत् कान्तका वा रासक्रीडालुलितललितं विश्लत्तत्केशपाशं मन्दोद्भिन्न श्रमजलकनं लोभनीयं त्वदङ्गं कारुण्याब्धे सकृदपि समालिङ्गितुं दर्शयेति प्रेमोन्मादाद् भुवनमदन त्वत्प्रियास्त्वां विलेपुः। एवं प्रायैर्विवशवचनैः आकुला गोपिकास्ताः त्वत्सन्देशैः प्रकृतिमनयत् सोदविज्ञानगर्भैः भूयस्ताभिर्मुदितमभिः त्वन्मयीभिर्वधूभिः तद्दत्वार्ता सरसमनयत् कानिचित् वासराणि त्वत्प्रोद्गानैः सहितमनिशं सर्वतो गेहकृत्यं त्वद्वार्तैव प्रसरतिमितः सैव चोत् स्वापलापाः चेष्टा प्रायस्त्वदनुहृदयः त्वन्मयं सर्वमेवं दृष्ट्वा तत्र व्यमुहतधिकं विस्मयादुद्धवोऽयं राधाया मे प्रियतममिदं मत्प्रियैवं ब्रवीति त्वं किं मौनं कलयसि सखे मानिनी मत्प्रियेव इद्यातेव प्रवदति सखि त्वत्प्रियो निर्जने माम् इत्थं वादैः अरमयतयं त्वत्प्रियामुत्पलाक्षीं येष्यामित्राग् अनुपगमनं केवलं कार्यभारात् विश्लेषेऽपि स्मरणदृढता सम्भवान् मास्तु खेदः। ब्रह्मानन्दे मिलति न चिरात् सङ्गमो वा वियोगः तुल्यो वा स्यात् इति तव गिरा सोकरो निर्व्यतास्ताः। एवं भक्तिः सकलभुवने नेक्षिता न श्रुता वा किं शास्त्रौघैः किमिह तपसा गोपिकाभ्यो नमोऽस्तु इत्यानन्दाकुलमुपगतं गोकुलात् उद्धवं तं दृष्ट्वा हृष्टो गुरुपुरपते पाहि माम् आमयोगात्। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।